नमो नमः सर्वेभ्यः। नमः सभाभ्यः सभापतिश्च। अद्य गङ्गादशहरा विद्यते। गङ्गादशहरायाः महत्त्वं किमस्ति? अस्मिन् दिने ज्येष्ठशुक्लपक्षे दशम्यां तिथौ गङ्गायाः अवतरणं पृथ्व्योपरि केन प्रकारेण सञ्जातं, कथं च इयं पुण्यसलिला भगवती गङ्गा अस्यां धरायां कथं समागता इत्यस्मिन् विषये श्रीमद्भागवते प्रतिपादितमस्ति। नवमस्कन्धे अष्टमोऽध्यायः। तस्मिन् अध्याये प्रतिपादितमस्ति यत् कथं केन प्रकारेण इयं गङ्गा समागता इत्यस्मिन् विषये प्रतिपादितमस्ति। इक्ष्वाकुवंशे एकः महान् राजा सञ्जातः, राजा सगरः। अनेन सगरेण राज्ञा अश्वमेधयज्ञस्य आयोजनं कृतम्। अश्वमेधयज्ञे सम्पूर्णयश्वमेधयज्ञः विधिविधानपुरस्सरः सञ्जातः इति हेतोः अश्वमेधयज्ञात् भयभीतो सञ्जातः इन्द्रः। अत एव इन्द्रेण विचारितम् अधुना किं कर्तव्यम्। अयं तु इन्द्र उपाधि गृहीष्यति, मम कदाचित् सिंहासने उपविष्टो भविष्यति। एतदर्थम् अनेन इन्द्रेण अर्वोपदिष्टयोगेन हरिमात्मनमीश्वरं तयोत्सृष्टं पशुं यज्ञे जहारश्च पुरन्दरः। समत्यास्तनया दृप्ता पितुरादेशकारिणः हयमन्वेषमाणस्ते समन्तात् न्यखनन् महीम्। अतएव एभिः सर्वैः अधुना अश्वमेधस्य यज्ञं राजभिः कृतम् इति हेतोः एकः सम्पूर्ण अश्वः विमोचितः। तस्य अश्वस्य अपहरणं केन कृतं? तर्हि अश्वस्य अपहरणम् अनेन इन्द्रेण कृतम्। अत एव इन्द्रेण अश्वस्य अपहरणं कृतम् इति हेतोः अधुना अश्वस्य अन्वेषणं कर्तव्यम् इति हेतोः तादृशी आज्ञां संधार्य अश्वस्य अन्वेषणार्थं 60,000 पुत्राः सगरस्य अश्व अन्वेषणार्थं निर्गताः। तैः सर्वैः 60,000 पुत्रैः आगमनं हरिद्वारमध्ये कृतं। हरिद्वारे तत्र कपिलमुनेः आश्रमः दृष्टः। तस्मिन् आश्रमे अश्वः विलोकितः। अयम् अश्वः इन्द्रेण अपहृत्य कपिलमुनेः आश्रमे गत्वा स्थापितः। बन्धनयुक्तः अश्वः कृतः आसीत्। एतदर्थम् अधुना अश्वमेधयज्ञस्य अश्वं विलोक्य 60,000 परिमितैः पुत्रैः विचारितम्। अनेनैव कपिलमुनिना एव अस्य अश्वस्य अपहरणं कृतं स्यात्। सोऽश्वमेधैरजयत् सर्ववेदसुरात्मकम् इति विचारितं यत् एषः वाजिहरश्चौरः आस्ते मीलितलोचनः प्रागुदिच्यां दिशि हयं ददृशुः कपिलान्तिके। एषः वाजिहरश्चौरः आस्ते मीलितलोचनः हन्यतां पाप इति 60,000 अत एव अश्वस्य एव तत्र विलोकनं कृत्वा अयमेव अश्वस्य चौरः इति मत्वा अस्य हननं कर्तव्यम् इति सर्वैः निर्णीतं। तस्मिन् अवसरे
कपिलमुनेः नेत्रनिमीलनम् आसीत्। उन्मीलनं सञ्जातं नेत्रस्य नेत्रोद्घाटनेन तत्र अग्निज्वाला निर्गता। अग्निज्वालातः एते 60सहस्रपरिमिताः पुत्राः कपिलमुनिक्रोधाग्निमध्ये ते सर्वे भस्मीभूताः सञ्जाताः। अधुना सगरेण ज्ञातम्, अत एव कपिलमुनेः आश्रमे समागतः सगरः क्षमायाचनां च कृत्वा पृष्टं यत् एतेषां सर्वेषां मुनीनां एतेषां सर्वेषां मम पुत्राणां केन प्रकारेण कथं च एतेषां सर्वेषां कल्याणं भवेत् इति भवद्भिरेव किञ्चित् अस्मान् बोधयतु, मां च बोधयतु इति संस्मृत्य इति प्रार्थनां संस्मृत्य अधुना अनेन कपिलमुनिना उक्तं यत् यदि स्वर्गात् गंगा समागमिष्यति तस्मिन् अवसरे गंगायाः जलस्य स्पर्शो भविष्यति, तदा एव एते सर्वे तव पुत्राः सजीवाः भविष्यन्ति। जलस्पर्शो भवतु, एतदर्थं तव पुत्राणां मुक्तिर्भविष्यति। अधुना कपिलमुनिना उक्तम् अयमस्वत्वं ग्रहण, अश्वमेधयज्ञः पूर्णां कुरु। तदनन्तरं तस्य सगरस्य पौत्रः अंशुमान् तेभ्यः राज्यं समर्प्य गंगायाः अवतरणं पृथ्व्योपरि भवेत्। एतदर्थं राज्ञा सहस्रवर्षपरिमितं तपश्चर्यां राज्ञा कृतं, किन्तु तथापि सफलता न प्राप्ता। तदनन्तरं तपस्यायाः उत्तरदायित्वम् अंशुमानेभ्यः प्रदत्तं। तेनापि बहु तपश्चर्यां कृत्वा देहत्यागः कृतः। अंशुमानस्य पुत्रः राजा दिलीपः सञ्जातः। तेन तपश्चर्या कृता। दिलीपः अपि सफलतां न गतः। दिलीपात् पुत्र भगीरथः सञ्जातः। भगीरथेन तपस्यायाः उत्तरदायित्वं प्राप्तम्। एवं बहु घोर तपश्चर्या कृता। अनेन प्रकारेण वंशाद् वंशं तपश्चर्याः क्रमः प्रचालितः। अन्ते च भगीरथराजा राज्ञा बहु तपश्चर्यां कृत्वा गंगायाः अवतरणं भवतु इति सफलतां प्राप्ता। तदनन्तरं कंदमूलं एतादृशं सर्वं भक्षयित्वा एकपदे एकाङ्गुष्ठस्योपरि स्थित्वा अनेन भगीरथेन 500 वर्षपर्यन्तं तपश्चर्या कृता। अन्ते च गंगा प्रसन्ना सञ्जाता। एवं उक्तं यत् मम भारः, अहं तु पृथ्व्योपरि आगमिष्यामि, किन्तु मम भारः कः सहिष्यति? अहं तु पाताले गमिष्यामि। एतदर्थं विचिन्त्य भगीरथेन पुनः महादेवस्य भगवान् शिवस्य तपश्चर्या कृता। गंगा अवतरणार्थं गंगा सज्जा सञ्जाता, स्वर्गात् सा समागता। भगवतः शिवस्य महादेवस्य जटायां गंगा स्थापिता। एवं मासाभ्यन्तरे सा गंगा जटायाम् एव स्थिता। तदनन्तरं मातृभिः प्रार्थना कृता। एतदर्थं गंगायाः धारत्रयं जटातः निर्गता। अत एव त्रिपदगामिनी गंगा इति अस्माभिः उच्यते। एवमेव प्रथमवारं गंगायाः स्पर्शः पृथ्व्योपरि सञ्जातः। तस्मिन् दिवसे गंगा दशहरा आसीत्। एतदर्थं
गङ्गायाः मूल यत्र प्रागट्यं सञ्जातं सा एव स्थानं तदेव स्थानं गङ्गोत्रीधाम इति अस्माभिः उच्यते। गङ्गा भागीरथी नाम्ना एव सम्पूजिता जाता। तदनन्तरम् अलकनन्दा तेन सह सम्मिलिता, गङ्गायाः जलेन सह सम्मिलिता। अत एव पूर्णगङ्गा उत्तराखण्ड हरिद्वार मध्ये प्रवहिता जाता। राजा भगीरथः स्य पृष्ठे पृष्ठे सञ्चालिता इयं गङ्गा सगरपुत्रस्य यस्मिन् स्थले रक्षायाः पर्वतः आसीत्, रक्षायाः स्पर्शेण, गङ्गायाः स्पर्शेण रक्षादुलितः एव सर्वे सगर 60,000 परिमिताः पुत्राः मोक्षतां गताः।